ओम श्रौत्रार्हन्ति जनेरून्नेर्महर्षिभिरहृतिमन्तोऽष्टो यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्मत्क्रमे तत्र 41 पाठः गतपाठः प्रवृत्तः। अस्मिन् 41 पाठे आदौ तावत् गर्ह विनिन्दने इत्यस्य धातोः आशीलिङ्ग आरभ्य सर्वाणि रूपाणि उक्तवन्तः। तदनन्तरं मार्ग अन्वेषणे कठिशोके इति यदि उपसर्गपूर्वकः प्रयुज्यते तर्हि अस्य उत्कण्ठार्थः गम्यते। ततः मृजु इति धातुः शौचालङ्कारयोः अर्थयोः पठितः। ततः मृषत् तितिक्षायां धृषप्रसहने एते च धातवः पठिताः। एवञ्च आधृषीयः गणः अत्र अस्माभिः सम्पन्नतां प्रति नीतः। ततः आदन्ताः धातवः पठितुमारब्धाः। तत्र कथ वाक्यप्रबन्धे इति धातुः आदौ पठितः। अत्र अतोलोपः इत्यनेन अकारस्य लोपः दृष्टः। अल्लोपस्य स्थानिवद्भावान् न वृद्धिः इति धातूनाम् अदन्तत्वेन पाठे प्रयोजनं भवति इत्यपि अस्माभिः दृष्टं। ततः कथयति इत्यादीनि रूपाणि उक्तानि। तत्र लट आरभ्य विधिलिङ् लकारं यावत् अस्माभिः रूपाणि उक्तानि सन्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। अचः परस्मिन् पूर्वविधौ इत्यत्र तु स्थानिनि सति यत् शास्त्रीयं कार्यं प्रसज्यते तस्य तदभावस्य च अशास्त्रीयस्याप्यतिदेश इति भाष्ये स्पष्टम्। अतोऽत्र थकारादकारे सति प्रसक्तस्य उपधावृद्ध्यभावस्य अशास्त्रीयत्वेऽप्यतिदेश इति सिद्धम् इति एतावत्पर्यन्तः व्याख्यागतः भागः अपि अस्माभिः गते पाठे पठितः। अयं चुरादिप्रकरणस्य 41 पाठः प्रवृत्तः। अधुना तावत् चुरादिप्रकरणस्यास्य अस्मत्क्रमे 42 पाठः। गतपाठः 41 आसीत्। अयं च 42 पाठः अस्मत्क्रमे आरब्धो भवति। तत्र आशीर्लिङ्गि रूपाणि द्रष्टव्यानि सन्ति। तदेव नाम प्रकृते आशीर्लिङ्गि कथ्यात् इति रूपं भवति। तत्र कथ णिच अतोलोपः इत्यनेन अकारस्य नाम कथीति धातुः भवत्येव। णेर्णिटि इत्यनेन णेः तत्र णेः लोपः भवति। अतः कथ्यात् कथ्यास्तां कथ्यासुः कथ्याः कथ्यास्तं कथ्यास्त कथ्यासं कथ्यास्व कथ्यास्म इति परस्मैपदपक्षे आत्मनेपदपक्षे कथयिषीष्ट कथयिषीयास्तां कथयिषीरन् कथयिषीष्ठाः कथयिषीयास्थां कथयिषीढ्वं कथयिषीय कथयिषीवहि कथयिषीमहि इति इमानि रूपाणि आत्मनेपदपक्षे च भवन्ति। लुङि तु कश्चन विशेषः उच्यमानः अस्ति। व्याख्याता कथयति लुङिचङि अचकथत् इत्यत्र सन्वत्वमाशङ्क्याः अग्लोपित्वादिति मूले उक्तं खलु अग्लोपित्वान्न दीर्घसन्वद्भावौ इति एवं खलु। सन्वल्लघुनिचङ्परे न ग्लोपे अनग्लोपे इत्युक्तमस्ति। तत्र अनग्लोपे अतः सन्वद्भावः
अपि न भवति, दीर्घोऽपि न भवति। एवं खलु इति तत्र मूले उक्तम्। अग्लोपि त्वां दीर्घसन्वतभावो व्याख्याता कथयति सन्वत्वविषये जायमानः अभ्यासदीर्घः सन्वत्वं नापेक्षते इति पृथगुक्तिः। एवं वरादौ सर्वत्र ज्ञेयम्। अग्रे वर इत्यादयः धातवः सन्ति खलु, तेषु अपि सर्वत्र इदं ज्ञेयम्। अतः दीर्घसन्वतभावादिकञ्च प्रकृते न भवति। अतः रूपम् अचकथत् इत्येव अग्रे दृश्यते। तत्र लटि परस्मैपदपक्षे अचकथत्, अचकथताम्, अचकथन्, अचकथः, अचकथतम्, अचकथत, अचकथम्, अचकथाव, अचकथाम। आत्मनेपदपक्षे अचकथत, अचकथेताम्, अचकथन्तः, अचकथथाः, अचकथेताम्, अचकथध्वम्, अचकथे, अचकथावहि, अचकथामहि। एवं खलु। लृङि परस्मैपदपक्षे अकथयिष्यत्, अकथयिष्यताम्, अकथयिष्यन्, अकथयिष्यः, अकथयिष्यतम्, अकथयिष्यत, अकथयिष्यम्, अकथयिष्याव, अकथयिष्याम। आत्मनेपदपक्षे अकथयिष्यत, अकथयिष्येताम्, अकथयिष्यन्त, अकथयिष्यथाः, अकथयिष्येथाम्, अकथयिष्यध्वम्, अकथयिष्ये, अकथयिष्यावहि, अकथयिष्यामि। ततः अग्रे धातुः अस्ति मूले वर ईप्सायां। वरयति, वारयतीति गतम्। एवं खलु। नाम तत्र वरयति इति पूर्वं नैव, वरयति इति तु अत्रत्यं रूपं भवति। वारयति इति गतम् इति कथयति। नाम वर इति धातुः पूर्वं पठितः वर्तते, सः तु गतः। सः रेफान्तः, अयं तु अदन्तः। अतः उपधा दीर्घः अत्र न भवति, स्थानिवद्भावात् इति भावः। सम्यक्। अतः लटि परस्मैपदपक्षे तत्र वरयति, वरयतः, वरयन्ति, वरयसि, वरयथः, वरयथ, वरयामि, वरयावः, वरयामः। आत्मनेपदपक्षे वरयते, वरयेते, वरयन्ते, वरयसे, वरयेथे, वरयेथे, वरये, वरयावहे, वरयामहे। लिटि परस्मैपदपक्षे वरयाञ्चकार, वरयाञ्चक्रतुः, वरयाञ्चक्रुः, वरयाञ्चकर्थ, वरयाञ्चक्रतुः, वरयाञ्चक्र, वरयाञ्चकार, वरयाञ्चक्र, वरयाञ्चकृव, वरयाञ्चकृम। ततः अग्रे भुविलिटि वरयां बभूव, वरयां बभूवतुः, वरयां बभूवुः, वरयां बभूविथ, वरयां बभूवथुः, वरयां बभूव, वरयां बभूव, वरयां बभूविव, वरयां बभूविम। असिलिटि वरयामास, वरयामासतुः, वरयामासुः, वरयामासिथ, वरयामासथुः, वरयामास, वरयामास, वरयामासिव, वरयामासिम। लुटि परस्मैपदपक्षे वरयिता, वरयितारौ, वरयितारः, वरयितासि, वरयितास्थः, वरयितास्थ। नैव, लिटि आत्मनेपदपक्षे अपि वक्तव्यानि खलु। वरयाञ्चक्रे, वरयाञ्चक्राते, वरयाञ्चक्रिरे, वरयाञ्चकृषे, वरयाञ्चक्राथे, वरयाञ्चकृढ्वे, वरयाञ्चक्रे, वरयाञ्चक्रिवहे, वरयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे वरयिता, वरयितारौ, वरयितारः, वरयितासि, वरयितास्थः, वरयितास्थ, वरयितास्मि, वरयितास्वः, वरयितास्मः। आत्मनेपदपक्षे वरयिता, वरयितारौ, वरयितारः, वरयितासे, वरयितासाथे, वरयिताध्वे, वरयिताहे, वरयितास्वहे, वरयितास्महे। एवं किल। ततः लृटि परस्मैपदपक्षे वरयिष्यति, वरयिष्यतः, वरयिष्यन्ति, वरयिष्यसि, वरयिष्यत्थः, वरयिष्यथ, वरयिष्यामि, वरयिष्यावः, वरयिष्यामः। एवं खलु। आत्मनेपदपक्षे वरयिष्यते, वरयिष्येते, वरयिष्यन्ते, वरयिष्यसे, वरयिष्येथे, वरयिष्यध्वे, वरयिष्ये, वरयिष्यावहे, वरयिष्यामहे। एवं खलु। ततः लोटि परस्मैपदपक्षे वरयतु, वरयतात्, वरयतां, वरयन्तु, वरय, वरयतात्,
वरयतं वरयत वरयाणि वरयाव वरयाम आत्मनेपदपक्षे वरयतां वरयेतां वरयन्तां वरयस्व वरयेथां वरयध्वं वरयै वरयावहै वरयामहै। लङि परस्मैपदपक्षे अवरयत् अवरयताम् अवरयन् अवरयः अवरयतम् अवरयत अवरयम् अवरयाव अवरयाम। आत्मनेपदपक्षे अवरयत अवरयेताम् अवरयन्त अवरयथाः अवरयेथाम् अवरयध्वम् अवरये अवरयावहि अवरयामहि। विधिः परस्मैपदपक्षे वरयेत् वरयेतां वरयेयुः वरयेह वरयेतं वरयेत वरयेयं वरयेव वरयेम। आत्मनेपदपक्षे वरयेत वरयेयातां वरयेरन् वरयेथाः वरयेयाथां वरयेध्वं वरयेय वरयेवहि वरयेमहि। अत्रापि अनग्लोपित्वात् सनोदभावः इत्वञ्चन भवति। अतः लुङि परस्मैपदपक्षे अववरत् अववरताम् अववरन् अववरः अववरतम् अववरत अववरम् अववराव अववराम। आत्मनेपदपक्षे अववरत अववरेताम् अववरन्त अववरथाः अववरेथाम् अववरध्वम् अववरे अववरावहि अववरामहि। ततः लृङि परस्मैपदपक्षे अवरयिष्यत् अवरयिष्यताम् अवरयिष्यन् अवरयिष्यः अवरयिष्यतम् अवरयिष्यत अवरयिष्यम् अवरयिष्याव अवरयिष्याम। आत्मनेपदपक्षे अवरयिष्यत अवरयिष्यत अवरयिष्येताम् अवरयिष्यन्त अवरयिष्यथाः अवरयिष्येथाम् अवरयिष्यध्वम् अवरयिष्ये अवरयिष्यावहि अवरयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः वर्तते गणसङ्ख्याने। मम पुस्तके मूले गण इति लेखितुं न, तत्र लेखनदोषकारणात् गण इति न लिखितम् अभूत्, तत्र लेखनीयं गणसङ्ख्याने इति धातुः वर्तते। तत्र णिचि गणि इति धातुः भवति। अतो लोपः इति अकारलोपस्य स्थानिवद्भावात् उपधः वृद्धिः न भवति। अतः गणि इत्येतस्य लटि परस्मैपदपक्षे गणयति गणयतः गणयन्ति गणयसि गणयथः गणयथ गणयामि गणयावः गणयामः। लिट्लकारे गणयाञ्चकार गणयाञ्चक्रतुः गणयाञ्चक्रुः गणयाञ्चक्रथ गणयाञ्चक्रतुः गणयाञ्चक्र गणयाञ्चकार गणयाञ्चक्र गणयाञ्चकृव गणयाञ्चकृम। भुविलिटि गणयां बभूव गणयां बभूवतुः गणयां बभूवुः गणयां बभूविथ गणयां बभूवथुः गणयां बभूव गणयां बभूव गणयां बभूविव गणयां बभूविम। असिलिटि गणयामास गणयामासतुः गणयामासुः गणयामासिथ गणयामासथुः गणयामास गणयामास गणयामासिव गणयामासिम। आत्मनेपदपक्षे गणयाञ्चक्रे गणयाञ्चक्राते गणयाञ्चक्रिरे गणयाञ्चकृषे गणयाञ्चक्राथे गणयाञ्चक्रुड्ढे गणयाञ्चक्रे गणयाञ्चकृवहे गणयाञ्चकृमहे। ततः अग्रे लुटि परस्मैपदपक्षे गणयिता गणयितारौ गणयितारः गणयितासि गणयितास्थः गणयितास्थ गणयितास्मि गणयितास्वः गणयितास्मः। आत्मनेपदपक्षे गणयिता गणयितारौ गणयितारः गणयितासे गणयितासाथे गणयिताध्वे गणयिताहे गणयितास्वहे गणयितास्महे। लृटि परस्मैपदपक्षे गणयिष्यति गणयिष्यतः गणयिष्यन्ति गणयिष्यसि गणयिष्यथः गणयिष्यथ गणयिष्यामि गणयिष्यावः गणयिष्यामः। आत्मनेपदपक्षे गणयिष्यते गणयिष्येते गणयिष्यन्ते गणयिष्यसे गणयिष्येथे गणयिष्यध्वे गणयिष्ये गणयिष्यावहे गणयिष्यामहे। ततः लोटि परस्मैपदपक्षे गणयतु गणयतात् गणयतां गणयन्तु गणय गणयतात् गणयतं गणयत गणयानि गणयाव गणयाम। आत्मनेपदपक्षे गणयतां गणयेतां गणयन्तां गणयस्व गणयेथां गणयध्वं गणयै गणयावहै गणयामहै। लङि परस्मैपदपक्षे अगणयत् अगणयताम् अगणयन् अगणयः अगणयतम् अगणयत अगणयम् अगणयाव अगणयाम। आत्मनेपदपक्षे अगणयत अगणयेताम् अगणयन्त अगणयथाः अगणयेथाम् अगणयध्वम् अगणये अगणयावहे अगणयावहि अगणयामहि। विधिः
गणयेत् गणयेतां गणयेयुः गणयेः गणयेतं गणयेत गणयेयं गणयेव गणयेम इति परस्मैपदपक्षे आत्मनेपदपक्षे गणयेत गणयेयातां गणयेरन् गणयेथाः गणयेयाथां गणयेध्वं गणयेय गणयेवहि गणयेमहि आशिनी गण्यात् गण्यास्तां गण्यासुः गण्याः गण्यास्तं गण्यास्त गण्यासं गण्यास्व गण्यास्म आत्मनेपदपक्षे गणयिषीष्ट गणयिषीयास्तां गणयिषीरन् गणयिषीष्ठाः गणयिषीयास्तां गणयिषीरन् गणयिषीढ्वं गणयिषीय गणयिषीवहि गणयिषीमहि वरधातोः आशीर्लिङ्गे रूपाणि मया नोक्तानि तत्रापि वर्यात् वरयिषीष्ट इत्यादीनि रूपाणि ज्ञेयानि अस्तु आम् इदानीं तत्र लुङि कश्चन विशेषः उच्यमानः वर्तते व्याख्याता कथयति च्यङि अल्लोपस्य स्थानिवत्वात् एवं खलु दीर्घसंवदभावयोरभावे अजगणदित्येव प्राप्ते आहा सूत्रं नाम प्रयोगः कः अपेक्षितः अजीगणत् अजगणत् इति रूपद्वयमपेक्षितम् अतः तस्य साधनायै तत्र सूत्रमुच्यते ईचगणः इत्यस्ति सम्यक् तत्र सूत्रे ई इति लुप्तप्रथमाकं पदं च इति अव्ययं गणः इति तु प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं नैव षष्ठ्यन्तं वर्तते गण इत्येतस्य षष्ठीविभक्तेः एकवचनान्तम् अस्ति व्याख्याता कथयति सन्वल्लघुनि चङ्परे न ग्लोपे इत्यतः चङ्परे इति अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्येति चानुवर्तते एवं खलु तदाह नाम सूत्रार्थमाह किं गणेरभ्यासस्य ईत् स्यात् चङ्परेणौ एवं खलु चादत् एवं खलु तत्र अतस्मृदृत्वर इति पूर्वसूत्रात् अदग्रहणं चकारादनुकृष्यते तदाह चादत् नाम पक्षे अदादेशोऽपि भवति गणेः अभ्यासस्य ईत् स्यात् चङ्परेणौ अपि च अदादेशोऽपि भवति अतः अदादेशपक्षे अजगणत् इति रूपम् ईदादेशपक्षे अजीगणत् इति च रूपं भवति इति भावः एवं खलु अतः तदेव अदादेशपक्षे अजगणत् अजगणताम् अजगणन् अजगणः अजगणतम् अजगणत अजगणम् अजगणाव अजगणाम आत्मनेपदपक्षे अजगणत अजगणेताम् अजगणन्त अजगणथाः अजगणेथाम् अजगणध्वम् अजगणे अजगणावहि अजगणामहि ईदादेशपक्षे अजीगणत् अजीगणताम् अजीगणन् अजीगणः अजीगणतम् अजीगणत अजीगणम् अजीगणाव अजीगणाम आत्मनेपदपक्षे अजीगणत अजीगणेताम् अजीगणन्त अजीगणथाः अजीगणेथाम् अजीगणध्वम् अजीगणे अजीगणावहि अजीगणामहि इति इमानि रूपाणि अत्र भवन्ति ततः अग्रे अग्रिमः लकारः भवति लृङ्लकारः तस्य परस्मैपदपक्षे अगणयिष्यत् अगणयिष्यताम् अगणयिष्यन् अगणयिष्यः अगणयिष्यतम् अगणयिष्यत अगणयिष्यम् अगणयिष्याव अगणयिष्याम समीचीनम् ततः अग्रिमः धातुः दृश्यते शठ ततश्च अग्रे श्वठ इत्यपि अस्ति सम्यगवभाषणे इत्युच्यते अवभाषणं नाम अपशब्दकथनम् अदन्तः अयमपि अतोलोपः इत्यनेन अलोपः भवति स्थानिवद्भावात् अतोपधायाः इत्यनेन उपधा दीर्घो न भवति इति अपि स्मर्तव्यं शठि इति णन्तः धातुः भवति तस्य लटि परस्मैपदपक्षे शठयति शठयतः शठयन्ति शठयसि शठयथः शठयथ शठयामि शठयावः शठयामः आत्मनेपदपक्षे शठयते शठयेते शठयन्ते शठयसे शठयेथे शठयध्वे शठये शठयावहे शठयामहे
लिटि परस्मैपदपक्षे षठयाञ्चकार षठयाञ्चक्रतुः षठयाञ्चक्रुः षठयाञ्चकर्थ षठयाञ्चक्रतुः षठयाञ्चक्र षठयाञ्चकार षठयाञ्चक्र षठयाञ्चकृव षठयाञ्चकृम भुवि लिटि षठयां बभूव षठयां बभूवतुः षठयां बभूवुः षठयां बभूविथ षठयां बभूवथुः षठयां बभूव षठयां बभूव षठयां बभूविव षठयां बभूविम असिलिटि षठयामास षठयामासतुः षठयामासुः षठयामासिथ षठयामासथुः षठयामास षठयामास षठयामासिव षठयामासिम आत्मनेपदपक्षे षठयाञ्चक्रे षठयाञ्चक्राते षठयाञ्चक्रिरे षठयाञ्चकृषे षठयाञ्चक्राथे षठयाञ्चकृड्भे षठयाञ्चक्रे षठयाञ्चकृवहे षठयाञ्चकृमहे समीचीनं। ततः लुटि परस्मैपदपक्षे षठयिता षठयितारौ षठयितारः षठयितासि षठयितास्थः षठयितास्थ षठयितास्मि षठयितास्वः षठयितास्मः आत्मनेपदपक्षे षठयिता षठयितारौ षठयितारः षठयितासे षठयितासाथे षठयिताध्वे षठयिताहे षठयितास्वहे षठयितास्महे लृटि परस्मैपदपक्षे षठयिष्यति षठयिष्यतः षठयिष्यन्ति षठयिष्यसि षठयिष्यथः षठयिष्यथ षठयिष्यामि षठयिष्यावः षठयिष्यामः आत्मनेपदपक्षे षठयिष्यते षठयिष्येते षठयिष्यन्ते षठयिष्यसे षठयिष्येथे षठयिष्यध्वे षठयिष्ये षठयिष्यावहे षठयिष्यामहे तथा लोटि परस्मैपदपक्षे षठयतु षठयतात् षठयतां षठयन्तु षठय षठयतात् षठयतं षठयत षठयानि षठयाव षठयाम आत्मनेपदपक्षे षठयतां षठयेतां षठयन्तां षठयस्व षठयेथां षठयध्वं षठयै षठयावहै षठयामहै ततः लङि परस्मैपदपक्षे अषठयत् अषठयताम् अषठयन् अषठयः अषठयतम् अषठयत अषठयम् अषठयाव अषठयाम आत्मनेपदपक्षे अषठयत अषठयेताम् अषठयन्त अषठयथाः अषठयेथाम् अषठयध्वम् अषठये अषठयावहि अषठयामहि विधिनीय परस्मैपदपक्षे षठयेत् षठयेतां षठयेयुः षठयेः षठयेतं षठयेत षठयेयं षठयेव षठयेम आत्मनेपदपक्षे षठयेत षठयेयातां षठयेरन् षठयेथाः षठयेयाथां षठयेध्वं षठयेय षठयेवहि षठयेमहि आश्लिनीय परस्मैपदपक्षे षठ्यात् षठ्यास्तां षठ्यासुः षठ्याः षठ्यास्तं षठ्यास्त षठ्यासं षठ्यास्व षठ्यास्म आत्मनेपदपक्षे षठयिषीष्ट षठयिषीयास्तां षठयिषीरन् षठयिषीष्ठाः षठयिषीयास्थां षठयिषीढ्वं षठयिषीय षठयिषीवहि षठयिषीमहि ततः लुङि परस्मैपदपक्षे अशषठत् अशषठताम् अशषठन् अशषठः अशषठतम् अशषठत अशषठम् अशषठाव अशषठाम आत्मनेपदपक्षे अशषठत अशषठेताम् अशषठन्त अशषठथाः अशषठेथाम् अशषठध्वम् अशषठे अशषठावहि अशषठामहि लृङि परस्मैपदपक्षे अषठयिष्यत् अषठयिष्यताम् अषठयिष्यन् अषठयिष्यः अषठयिष्यतम् अषठयिष्यत अषठयिष्यम् अषठयिष्याव अषठयिष्याम आत्मनेपदपक्षे अषठयिष्यत अषठयिष्येताम् अषठयिष्यन्त अषठयिष्यथाः अषठयिष्येथाम् अषठयिष्यध्वम् अषठयिष्ये अषठयिष्यावहि अषठयिष्यामहि इति षठधातोः रूपाणि भवन्ति। अस्मिन्नेव अर्थे अग्रे धातुः वर्तते श्वठ इति अस्य तत्र णिचि श्वठि इति धातुसम्पन्नः भवति तदेव अदन्तः इति कृत्वा अलोपस्य स्थानिवद्भावात् उपधः वृद्धिः न भवति अतः उपधः वृद्धिः न भवति ततश्च लटि परस्मैपदपक्षे श्वठयति श्वठयतः श्वठयन्ति श्वठयसि श्वठयथः श्वठयथ श्वठयामि श्वठयावः श्वठयामः आत्मनेपदपक्षे श्वठयते श्वठयेते श्वठयन्ते श्वठयसे श्वठयेथे श्वठयध्वे श्वठये श्वठयावहे श्वठयामहे लिटि परस्मैपदपक्षे श्वठयाञ्चकार श्वठयाञ्चक्रतुः श्वठयाञ्चक्रुः श्वठयाञ्चकर्थ श्वठयाञ्चक्रतुः श्वठयाञ्चक्र श्वठयाञ्चकार श्वठयाञ्चकृव
श्वठयान् चकार श्वठयान् चकर श्वठयान् चकृव श्वठयान् चकृम भुविलिटि श्वठयां बभूव श्वठयां बभूवतुः श्वठयां बभूवुः श्वठयां बभूविथ श्वठयां बभूवथुः श्वठयां बभूव श्वठयां बभूव श्वठयां बभूविव श्वठयां बभूविम आत्मनेपदपक्षे श्वठयां चक्रे श्वठयां चक्राते श्वठयां चक्रिरे श्वठयां चकृषे श्वठयां चक्राथे श्वठयां चकृड्भे श्वठयां चक्रे श्वठयां चकृबहे श्वठयां चकृमहे। ततः लुटि परस्मैपदपक्षे श्वठयिता श्वठयितारो श्वठयितारः श्वठयितासे श्वठयितासाथे श्वठयिताद्भे श्वठयिताहे श्वठयितास्वहे श्वठयितास्महे। आत्मनेपदपक्षे श्वठयिता श्वठयितारो श्वठयितारः नैव पूर्वं परस्मैपदपक्षे वक्तव्यानि खलु। श्वठयिता श्वठयितारो श्वठयितारः श्वठयितासि श्वठयितास्थः श्वठयितास्थ श्वठयितास्मि श्वठयितास्वः श्वठयितास्मः। आत्मनेपदपक्षे श्वठयिता श्वठयितारो श्वठयितारः श्वठयितासे श्वठयितासाथे श्वठयिताद्भे श्वठयिताहे श्वठयितास्वहे श्वठयितास्महे। लृटि परस्मैपदपक्षे श्वठयिष्यति श्वठयिष्यतः श्वठयिष्यन्ति श्वठयिष्यसि श्वठयिष्यथः श्वठयिष्यथ श्वठयिष्यामि श्वठयिष्यावः श्वठयिष्यामः। आत्मनेपदपक्षे श्वठयिष्यते श्वठयिष्येते श्वठयिष्यन्ते श्वठयिष्यसे श्वठयिष्येथे श्वठयिष्यध्वे श्वठयिष्ये श्वठयिष्यावहे श्वठयिष्यामहे। लोटि परस्मैपदपक्षे श्वठयतु श्वठयतात् श्वठयतां श्वठयन्तु श्वठय श्वठयतात् श्वठयतं श्वठयत श्वठयानि श्वठयाव श्वठयाम। आत्मनेपदपक्षे श्वठयतां श्वठयेतां श्वठयन्तां श्वठयस्व श्वठयेथां श्वठयध्वं श्वठयै श्वठयावहै श्वठयामहै। लङि परस्मैपदपक्षे अश्वठयत् अश्वठयताम् अश्वठयन् अश्वठयः अश्वठयतम् अश्वठयत अश्वठयम् अश्वठयाव अश्वठयाम। आत्मनेपदपक्षे अश्वठयता अश्वठयेताम् अश्वठयन्त अश्वठयथाः अश्वठयेथाम् अश्वठयध्वम् अश्वठये अश्वठयावहि अश्वठयामहि। ततः विधिलिङ्गे परस्मैपदपक्षे अश्वठयत अश्वठयेतां नैव अश्वठयत् अश्वठयताम् अश्वठयन् अश्वठयः अश्वठयतम् अश्वठयत अश्वठयम् अश्वठयाव अश्वठयाम। आत्मनेपदपक्षे अश्वठयत अश्वठयेताम् अश्वठयन्त अश्वठयथाः अश्वठयेथाम् अश्वठयध्वम् अश्वठये अश्वठयावहि अश्वठयामहि। तदनन्तरं विधिलिङ्गे परस्मैपदपक्षे श्वठयेत् श्वठयेतां श्वठयेयुः श्वठयेः श्वठयेतं श्वठयेत श्वठयेयं श्वठयेव श्वठयेम। आत्मनेपदपक्षे श्वठयेत श्वठयेयातां श्वठयेरन् श्वठयेथाः श्वठयेयाथां श्वठयेध्वं श्वठयेय श्वठयेवहि श्वठयेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे श्वठ्यात् श्वठ्यास्तां श्वठ्यासुः श्वठ्याः श्वठ्यास्तं श्वठ्यास्ता श्वठ्यासं श्वठ्यास्व श्वठ्यास्म। आत्मनेपदपक्षे श्वठयिषीष्ट श्वठयिषीयास्तां श्वठयिषीरन् श्वठयिषीष्ठाः श्वठयिषीयास्थां श्वठयिषीध्वं श्वठयिषीय श्वठयिषीवहि श्वठयिषीमहि। ततः लुङि परस्मैपदपक्षे अशश्वठत् अशश्वठताम् अशश्वठन् अशश्वठः अशश्वठतम् अशश्वठत अशश्वठम् अशश्वठाव अशश्वठाम। आत्मनेपदपक्षे अशश्वठता अशश्वठेताम् अशश्वठन्त अशश्वठथाः अशश्वठेथाम् अशश्वठध्वम् अशश्वठे अशश्वठावहि अशश्वठामहि। आशीलिङ्गे परस्मै नैव लृङ्लकारे परस्मैपदपक्षे अश्वठयिष्यत् अश्वठयिष्यताम् अश्वठयिष्यन् अश्वठयिष्यः अश्वठयिष्यतम् अश्वठयिष्यत अश्वठयिष्यम् अश्वठयिष्याव अश्वठयिष्याम। आत्मनेपदपक्षे अश्वठयिष्यत अश्वठयिष्येताम् अश्वठयिष्यन्त अश्वठयिष्यथाः अश्वठयिष्येथाम् अश्वठयिष्यध्वम् अश्वठयिष्ये अश्वठयिष्यावहि अश्वठयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रिमः धातुः वर्तते, धातुद्वयमस्ति। पठवठग्रन्थे ग्रन्थार्थे इदं धातुद्वयं भवति।
तत्र आदौ पठधातोः रूपाणि वदामः। पठ वठ एवम्। अत्र णिचि पठि इति धातुः भवति। अतः अत्र लटि परस्मैपदपक्षे पठयति पठयतः पठयन्ति पठयसि पठयथः पठयथ पठयामि पठयावः पठयामः। अपि च अत्र अवधानं कुर्वन्तु, अत्र पाठभेदः अपि दृश्यते। अन्येषु पुस्तकेषु पठ इत्यपि अस्ति। वस्तुतः पठ इत्येव स्यात्, टकारान्तता एव स्यात् अस्य। अतः द्वित्राः पाठः द्रष्टव्यः। परन्तु अस्मत्पुरतः यः पाठः अस्ति तत्र तु ठोपधत्वेन एव एतद्धातुद्वयं दृश्यमानं वर्तते। अस्तु, पठयति पठयतः पठयन्ति पठयसि पठयथः पठयथ पठयामि पठयावः पठयामः। आत्मनेपदपक्षे पठयते पठयेते पठयन्ते पठयसे पठयेथे पठयध्वे पठये पठयावहे पठयामहे। ततः लिटि परस्मैपदपक्षे पठयाञ्चकार पठयाञ्चक्रतुः पठयाञ्चक्रुः पठयाञ्चकर्थ पठयाञ्चक्रतुः पठयाञ्चक्र पठयाञ्चकार पठयाञ्चकर पठयाञ्चकृव पठयाञ्चकृम। भुवि लिटि पठयां बभूव पठयां बभूवतुः पठयां बभूवुः पठयां बभूविथ पठयां बभूवथुः पठयां बभूव पठयां बभूव पठयां बभूविव पठयां बभूविम। ततः असि लिटि पठयामास पठयामासतुः पठयामासुः पठयामासिथ पठयामासथुः पठयामास पठयामास पठयामासिव पठयामासिम। ततः आत्मनेपदपक्षे पठयाञ्चक्रे पठयाञ्चक्राते पठयाञ्चक्रिरे पठयाञ्चकृषे पठयाञ्चक्राते पठयाञ्चकृढ्वे पठयाञ्चक्रे पठयाञ्चकृवहे पठयाञ्चकृमहे। लुटि परस्मैपदपक्षे पठयिता पठयितारौ पठयितारः पठयितासि पठयितास्थः पठयितास्ता पठयितास्थ पठयितास्मि पठयितास्वः पठयितास्मः। आत्मनेपदपक्षे पठयिता पठयितारौ पठयितारः पठयितासे पठयितासाथे पठयिताध्वे पठयिताहे पठयितास्वहे पठयितास्महे। ततः लृटि परस्मैपदपक्षे पठयिष्यति पठयिष्यतः पठयिष्यन्ति पठयिष्यसि पठयिष्यथः पठयिष्यथ पठयिष्यामि पठयिष्यावः पठयिष्यामः। आत्मनेपदपक्षे पठयिष्यते पठयिष्येते पठयिष्यन्ते पठयिष्यसे पठयिष्येथे पठयिष्यध्वे पठयिष्ये पठयिष्यावहे पठयिष्यामहे। तथा लोटि परस्मैपदपक्षे पठयतु पठयतात् पठयतां पठयन्तु पठय पठयतात् पठयतं पठयता पठयानि पठयाव पठयाम। आत्मनेपदपक्षे पठयतां पठयेतां पठयन्तां पठयस्व पठयेथां पठयध्वं पठयै पठयावहै पठयामहै। लङि परस्मैपदपक्षे अपठयत् अपठयताम् अपठयन् अपठयः अपठयतम् अपठयता अपठयम् अपठयाव अपठयाम। आत्मनेपदपक्षे अपठयत अपठयेताम् अपठयन्त अपठयथाः अपठयेथाम् अपठयध्वम् अपठये अपठयावहि अपठयामहि। विधिलिङ्गि परस्मैपदपक्षे पठयेत् पठयेतां पठयेयुः पठयेः पठयेतं पठयेता पठयेयं पठयेव पठयेम। आत्मनेपदपक्षे पठयेत पठयेयातां पठयेरन् पठयेथाः पठयेयाथां पठयेध्वं पठयेय पठयेवहि पठयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे पठ्यात् पठ्यास्तां पठ्यासुः पठ्याः पठ्यास्तं पठ्यास्ता पठ्यासं पठ्यास्व पठ्यास्म। आत्मनेपदपक्षे पठयिषीष्ट पठयिषीयास्तां पठयिषीरन् पठयिषीष्ठाः पठयिषीयास्थां पठयिषीढ्वं पठयिषीय पठयिषीवहि पठयिषीमहि। लुङि परस्मैपदपक्षे अपपठत् अपपठत् अपपठः अपपठताम् अपपठन् अपपठः अपपठतम् अपपठत अपपठम् अपपठाव अपपठाम। आत्मनेपदपक्षे अपपठत अपपठेताम् अपपठन्त अपपठथाः अपपठेथाम् अपपठध्वम् अपपठे अपपठावहि अपपठामहि। लृङि परस्मैपदपक्षे
अपठयिष्यत् अपठयिष्यताम् अपठयिष्यन् अपठयिष्यः अपठयिष्यतम् अपठयिष्यत अपठयिष्यम् अपठयिष्याव अपठयिष्याम आत्मनेपदपक्षे अपठयिष्यत अपठयिष्येताम् अपठयिष्यन्त अपठयिष्यथाः अपठयिष्येथाम् अपठयिष्यध्वम् अपठयिष्ये अपठयिष्यावहि अपठयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे अस्ति वठ ग्रन्थार्थकः एव वठ इति धातुः अस्यापि रूपाणि वदामः। परस्मैपदपक्षे वठयति वठयतः वठयन्ति वठयसि वठयथः वठयथ वठयामि वठयावः वठयामः आत्मनेपदपक्षे वठयते वठयेते वठयन्ते वठयसे वठयेथे वठयध्वे वठये वठयावहे वठयामहे। ततः लिटि परस्मैपदपक्षे वठयाञ्चकार वठयाञ्चक्रतुः वठयाञ्चक्रुः वठयाञ्चकर्थ वठयाञ्चक्रतुः वठयाञ्चक्र वठयाञ्चकार वठयाञ्चकर वठयाञ्चक्रुव वठयाञ्चक्रुम भुवि लिटि वठयां बभूव वठयां बभूवतुः वठयां बभूवुः वठयां बभूविथ वठयां बभूवथुः वठयां बभूव वठयां बभूव वठयां बभूविव वठयां बभूविम असि लिटि वठयामास वठयामासतुः वठयामासुः वठयामासिथ वठयामासथुः वठयामास वठयामास वठयामासिव वठयामासिम आत्मनेपदे वठयाञ्चक्रे वठयाञ्चक्राते वठयाञ्चक्रिरे वठयाञ्चकृषे वठयाञ्चक्राथे वठयाञ्चकृढ्वे वठयाञ्चक्रे वठयाञ्चक्रुवहे वठयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे वठयिता वठयितारौ वठयितारः वठयितासि वठयितास्थः वठयितास्थ वठयितास्मि वठयितास्वः वठयितास्मः आत्मनेपदपक्षे वठयिता वठयितारौ वठयितारः वठयितासे वठयितासाथे वठयिताध्वे वठयिताहे वठयितास्वहे वठयितास्महे। ततः लृटि परस्मैपदपक्षे वठयिष्यति वठयिष्यतः वठयिष्यन्ति वठयिष्यसि वठयिष्यथः वठयिष्यथ वठयिष्यामि वठयिष्यावः वठयिष्यामः आत्मनेपदपक्षे वठयिष्यते वठयिष्येते वठयिष्यन्ते वठयिष्यसे वठयिष्येथे वठयिष्यध्वे वठयिष्ये वठयिष्यावहे वठयिष्यामहे। ततः लोटि परस्मैपदपक्षे वठयतु वठयतात् वठयतां वठयन्तु वठय वठयतात् वठयतं वठयत वठयानि वठयाव वठयाम आत्मनेपदपक्षे वठयतां वठयेतां वठयन्तां वठयस्व वठयेथां वठयध्वं वठयै वठयावहै वठयामहै। ततः लङि परस्मैपदपक्षे अवठयत् अवठयताम् अवठयन् अवठयः अवठयतम् अवठयत अवठयम् अवठयाव अवठयाम आत्मनेपदपक्षे अवठयत अवठयेताम् अवठयन्त अवठयथाः अवठयेथाम् अवठयध्वम् अवठये अवठयावहि अवठयामहि विधिलिङ्गि परस्मैपदपक्षे वठयेत् वठयेतां वठयेयुः वठयेः वठयेतं वठयेत वठयेयं वठयेव वठयेम आत्मनेपदपक्षे वठयेत वठयेयातां वठयेरन् वठयेथाः वठयेयाथां वठयेध्वम् वठयेय वठयेवहि वठयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे वठ्यात् वठ्यास्तां वठ्यासुः वठ्याः वठ्यास्तं वठ्यास्ता वठ्यासं वठ्यास्व वठ्यास्म आत्मनेपदपक्षे वठयिषीष्ट वठयिषीयास्तां वठयिषीरन् वठयिषीष्ठाः वठयिषीयास्थां वठयिषीध्वं वठयिषीय वठयिषीवहि वठयिषीमहि। लुङि परस्मैपदपक्षे अववठत् अववठताम् अववठन् अववठः अववठतम् अववठत अववठम् अववठाव अववठाम आत्मनेपदपक्षे अववठता अववठेताम् अववठन्त अववठथाः अववठेथाम् अववठध्वम् अववठे अववठावहि अववठामहि। ततः लृङि परस्मैपदपक्षे अवठयिष्यत् अवठयिष्यताम् अवठयिष्यन् अवठयिष्यः अवठयिष्यतम् अवठयिष्यत अवठयिष्यम् अवठयिष्याव अवठयिष्याम आत्मनेपदपक्षे अवठयिष्यत अवठयिष्येताम् अवठयिष्यन्त अवठयिष्यथाः अवठयिष्येथाम् अवठयिष्यध्वम् अवठयिष्ये अवठयिष्यावहि अवठयिष्यामहि। ततः अग्रे धातुः भवति राह त्यागे त्यागार्थकः एषः धातुः भवति। तस्य
लङः एकं रूपं दत्तमस्ति अररहत् इति। अस्तु, कर्मशः रूपाणि वदामः। अण्यन्तः रहि इति धातुः भवति, उपधः वृद्धिस्तु न भवति, अल्लोपस्य स्थानिवद्भावात्। अस्तु, तत्र लटिपरस्मैपदपक्षे रहयति रहयतः रहयन्ति रहयसि रहयथः रहयथ रहयामि रहयावः रहयामः। आत्मनेपदपक्षे रहयते रहयेते रहयन्ते रहयसे रहयेथे रहयध्वे रहये रहयावहे रहयामहे। ततः लिटिपरस्मैपदपक्षे रहयांचकार रहयांचक्रतुः रहयांचक्रुः रहयांचकर्थ रहयांचक्रतुः रहयांचक्र रहयांचकार रहयांचकर रहयांचकृव रहयांचक्रम। भुवि लिटि रहयां बभूव रहयां बभूवतुः रहयां बभूवुः रहयां बभूविथ रहयां बभूवथुः रहयां बभूव रहयां बभूव रहयां बभूविव रहयां बभूविम। असि लिटि रहयामास रहयामासतुः रहयामासुः रहयामासिथ रहयामासतुः रहयामास रहयामास रहयामासिव रहयामासिम। आत्मनेपदपक्षे रहयांचक्रे रहयांचक्राते रहयांचक्रिरे रहयांचकृषे रहयांचक्राथे रहयांचकृड्वे रहयांचक्रे रहयांचकृवहे रहयांचकृमहे। ततः लुटिपरस्मैपदपक्षे रहयिता रहयितारौ रहयितारः रहयितासि रहयितास्थः रहयितास्था रहयितास्मि रहयितास्वः रहयितास्म। आत्मनेपदपक्षे रहयिता रहयितारौ रहयितारः रहयितासे रहयितासाथे रहयिताध्वे रहयिताहे रहयितास्वहे रहयितास्महे। लृटिपरस्मैपदपक्षे रहयिष्यति रहयिष्यतः रहयिष्यन्ति रहयिष्यसि रहयिष्यथः रहयिष्यथ रहयिष्यामि रहयिष्यावः रहयिष्याम। आत्मनेपदपक्षे रहयिष्यते रहयिष्येते रहयिष्यन्ते रहयिष्यसे रहयिष्येथे रहयिष्यध्वे रहयिष्ये रहयिष्यावहे रहयिष्यामहे। ततः लोटिपरस्मैपदपक्षे रहयतु रहयतात् रहयतां रहयन्तु रहय रहयतात् रहयतं रहयत रहयाणि रहयाव रहयाम। आत्मनेपदपक्षे रहयतां रहयेतां रहयन्तां रहयस्व रहयेथां रहयध्वं रहयै रहयावहै रहयामहै। लङिपरस्मैपदपक्षे अरहयत् अरहयताम् अरहयन् अरहयः अरहयतम् अरहयत अरहयम् अरहयाव अरहयाम। आत्मनेपदपक्षे अरहयत अरहयेताम् अरहयन्त अरहयथाः अरहयेथाम् अरहयध्वम् अरहये अरहयावहि अरहयामहि। ततः विद्रीपरस्मैपदपक्षे रहयेत् रहयेतां रहयेयुः रहयेः रहयेतं रहयेत रहयेयं रहयेव रहयेम। आत्मनेपदपक्षे रहयेत रहयेयातां रहयेरन् रहयेथाः रहयेयाथां रहयेध्वं रहयेय रहयेवहि रहयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे रह्यात् रह्यास्तां रह्यासुः रह्याः रह्यास्तं रह्यास्ता रह्यासं रह्यास्व रह्यास्म। आत्मनेपदपक्षे रहयिषीष्ट रहयिषीयास्तां रहयिषीरन् रहयिषीष्ठाः रहयिषीयास्तां रहयिषीढ्वं रहयिषीय रहयिषीवहि रहयिषीमहि। ततः लुङिपरस्मैपदपक्षे अररहत् अररहताम् अररहन् अररहः अररहतम् अररहत अररहम् अररहाव अररहाम। आत्मनेपदपक्षे अररहता अररहेताम् अररहन्त अररहथाः अररहेथाम् अररहध्वम् अररहे अररहावहि अररहामहि। ततः लृङिपरस्मैपदपक्षे अरहयिष्यत् अरहयिष्यताम् अरहयिष्यन् अरहयिष्यः अरहयिष्यतम् अरहयिष्यत अरहयिष्यम् अरहयिष्याव अरहयिष्याम। आत्मनेपदपक्षे अरहयिष्यत अरहयिष्येताम् अरहयिष्यन्त अरहयिष्यथाः अरहयिष्येथाम् अरहयिष्यध्वम् अरहयिष्ये अरहयिष्यावहि अरहयिष्यामहि इति इमानि रूपाणि अस्य धातोः भवन्ति।
इदानीम् अग्रे धातुः दृश्यते स्तनगदी देवशब्दे इत्यस्ति। स्तन इति एकः धातुः वर्तते, गदी इति अपरः धातुः वर्तते। एते द्वौ अपि धातुः तत्र देवशब्दार्थे वर्तेते इति धातोः अर्थः वर्तते। तत्र व्याख्याता कथयति स्तनगदी देवशब्द इति पर्जन्यगर्जने इत्यर्थः। नाम पर्जन्यगर्जनार्थे अयं धातुः भवति। स्तनश्च गतिश्चेति द्वन्द्वः, नाम मूले द्वन्द्वः अस्ति इति व्याख्याता अभिप्रैति। एवं खलु। गदीति इकानिर्देशः, एवं गदीति इकानिर्देशः वर्तते, सः ईदित् अस्ति इति तु नास्ति। गदेत्यकारान्तात् इकि लोपे गदीति निर्देशः इति। गद इति अकारान्तात् इकि लोपे, नाम अकारान्तात् धातोः यदा इकानिर्देशः क्रियते तदा गद इक अतो लोपः भवति, गद् इक गदीति निर्देशः, नाम इकानिर्देशः अत्र धातोः कृतः वर्तते। तस्य अग्रे कथयति एवञ्च प्राकरणिकम् अदन्तत्वं न व्याहन्यते। प्राकरणिकम् अदन्तत्वं यद् वर्तते, नाम अदन्तत्वमेव तस्य अदन्ताः एव धातवः अत्र प्रकरणे पठ्यमानाः सन्ति, ते एव धातवः अत्र भवन्ति, तेन अत्र व्याहन्यन्ते, नाम तेषां व्याघातः अत्र न क्रियते, नाम अदन्तत्वेन एव तत्र पाठः भवति इति भावः। समीचीनं। तर्हि शब्दार्थकम् एतद् धातुद्वयं भवति। अत्र रूपाणि इदानीम् अस्माभिः वक्तव्यानि सन्ति। मूलं पश्यामश्चेत् स्तनयति गदयति अजगदत् इति रूपत्रयमेव, नाम रूपद्वयं गदधातोः प्रदत्तं वर्तते, एकं रूपं स्तनधातोः स्तनयति इति रूपं च प्रदत्तं वर्तते। समीचीनं। लटिपरस्मैपदपक्षे स्तनयति स्तनयतः स्तनयन्ति स्तनयसि स्तनयथः स्तनयथ स्तनयामि स्तनयावः स्तनयामः। आत्मनेपदपक्षे स्तनयते स्तनयेते स्तनयन्ते स्तनयसे स्तनयेथे स्तनयद्भ्ये स्तनये स्तनयावहे स्तनयामहे। लिटिपरस्मैपदपक्षे स्तनयाञ्चकार स्तनयाञ्चक्रतुः स्तनयाञ्चक्रुः स्तनयाञ्चकर्थः स्तनयाञ्चक्रतुः स्तनयाञ्चक्र स्तनयाञ्चकार स्तनयाञ्चकर स्तनयाञ्चकृव स्तनयाञ्चक्रम। भूलिटि स्तनयां बभूव स्तनयां बभूवतुः स्तनयां बभूवुः स्तनयां बभूविथ स्तनयां बभूवतुः स्तनयां बभूव स्तनयां बभूव स्तनयां बभूविव स्तनयां बभूविम। असिरिटि स्तनयामास स्तनयामासतुः स्तनयामासुः स्तनयामासिथ स्तनयामासतुः स्तनयामास स्तनयामास स्तनयामासिव स्तनयामासिम। आत्मनेपदपक्षे स्तनयाञ्चकार स्तनयाञ्चक्रतुः स्तनयाञ्चक्रुः स्तनयाञ्चक्रे चकृषे स्तनयाञ्चक्राथे स्तनयाञ्चक्रे स्तनयाञ्चक्राथे स्तनयाञ्चक्रिरे स्तनयाञ्चकृषे स्तनयाञ्चक्राथे चक्राथे स्तनयाञ्चकृढे स्तनयाञ्चक्रे स्तनयाञ्चकृवहे स्तनयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे स्तनयिता स्तनयितारौ स्तनयितारः स्तनयितासि स्तनयितास्थः स्तनयितास्थः स्तनयितास्मि स्तनयितास्वः स्तनयितास्मः। आत्मनेपदपक्षे स्तनयिता स्तनयितारौ स्तनयितारः स्तनयितासे स्तनयितासाथे स्तनयिताद्धे स्तनयिताहे स्तनयितास्वहे स्तनयितास्महे। ततः लृटिपरस्मैपदपक्षे स्तनयिष्यति स्तनयिष्यतः स्तनयिष्यन्ति स्तनयिष्यसि स्तनयिष्यथः स्तनयिष्यथः स्तनयिष्यामि स्तनयिष्यावः स्तनयिष्यामः। आत्मनेपदपक्षे स्तनयिष्यते स्तनयिष्येते स्तनयिष्यन्ते स्तनयिष्यसे स्तनयिष्येथे स्तनयिष्यद्धे स्तनयिष्ये स्तनयिष्यावहे स्तनयिष्यामहे। ततः लोटिपरस्मैपदपक्षे स्तनयतु स्तनयतात् स्तनयतां स्तनयन्तु स्तनय स्तनयतात् स्तनयतं स्तनयत स्तनयं स्तनयानि स्तनयाव स्तनयाम। आत्मनेपदपक्षे स्तनयतां स्तनयेतां स्तनयन्तां स्तनयस्व स्तनयेथां स्तनयध्वं स्तनयै स्तनयावहै स्तनयामहै। ततः लङिपरस्मैपदपक्षे अस्तनयत् अस्तनयताम् अस्तनयन्
अस्तनयः अस्तनयतम् अस्तनयत अस्तनयम् अस्तनयाव अस्तनयाम आत्मनेपदपक्षे अस्तनयत अस्तनयेताम् अस्तनयन्त अस्तनयथाः अस्तनयेथाम् अस्तनयध्वम् अस्तनये अस्तनयावहि अस्तनयामहि। ततः विधिलिङ्गपरस्मैपदपक्षे स्तनयेत् स्तनयेतां स्तनयेयुः स्तनयेः स्तनयेतं स्तनयेत स्तनयेयं स्तनयेव स्तनयेम आत्मनेपदपक्षे स्तनयेत स्तनयेयातां स्तनयेरन् स्तनयेथाः स्तनयेयाथां स्तनयेध्वं स्तनयेय स्तनयेवहि स्तनयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे स्तन्यात् स्तन्यास्तां स्तन्यासुः स्तन्याः स्तन्यास्तं स्तन्यास्ता स्तन्यासं स्तन्यास्व स्तन्यास्म आत्मनेपदपक्षे स्तनयिषीष्ट स्तनयिषीयास्तां स्तनयिषीरन् स्तनयिषीष्ठाः स्तनयिषीयास्थां स्तनयिषीढ्वं स्तनयिषीय स्तनयिषीवहि स्तनयिषीमहि। ततः लुङिपरस्मैपदपक्षे अतस्तनत् अतस्तनताम् अतस्तनन् अतस्तनः अतस्तनतम् अतस्तनत अतस्तनम् अतस्तनाव अतस्तनाम षट्पूर्वाः गयः इत्यादिकमपि अत्र चिन्तनीयम्। आत्मनेपदपक्षे अतस्तनत अतस्तनेताम् अतस्तनन्त अतस्तनथाः अतस्तनेथाम् अतस्तनध्वम् अतस्तने अतस्तनावहि अतस्तनामहि। ततः लृङिपरस्मैपदपक्षे अस्तनयिष्यत् अस्तनयिष्यताम् अस्तनयिष्यन् अस्तनयिष्यः अस्तनयिष्यत्तम् अस्तनयिष्यत अस्तनयिष्यम् अस्तनयिष्याव अस्तनयिष्याम आत्मनेपदपक्षे अस्तनयिष्यत अस्तनयिष्येताम् अस्तनयिष्यन्त अस्तनयिष्यथाः अस्तनयिष्येथाम् अस्तनयिष्यध्वम् अस्तनयिष्ये अस्तनयिष्याभिः अस्तनयिष्यामहि इति। अग्रे धातुः भवति गद। तस्य रूपद्वयं दत्तमस्ति। लटः एकं गदयति, लुङः अपरञ्च अगदयत् अजगदत् इति। लुङः इदं रूपं भवति अजगदत् इति। अस्तु, तत्र इकानिर्देशः अस्य कृतः वर्तते। वस्तुतः अयम् अदन्तः एव धातुः इत्युक्तमेव। अतः लटि परस्मैपदपक्षे तत्र गदयति गदयतः गदयन्ति गदयसि गदयथः गदयथः गदयामि गदयावः गदयामः आत्मनेपदपक्षे गदयते गदयेते गदयन्ते गदयसे गदयेते गदयध्वे गदये गदयावहे गदयामहे। ततः लिटि परस्मैपदपक्षे गदयाञ्चकार गदयाञ्चक्रतुः गदयाञ्चक्रुः गदयाञ्चकर्थ गदयाञ्चकृतुः गदयाञ्चक्र गदयाञ्चकार गदयाञ्चकर गदयाञ्चकृव गदयाञ्चकृम। भुविलिटि गदयां बभूव गदयां बभूवतुः गदयां बभूवुः गदयां बभूविथ गदयां बभूवथुः गदयां बभूव गदयां बभूव गदयां बभूविव गदयां बभूविम। असिलिटि गदयामास गदयामासतुः गदयामासुः गदयामासिथ गदयामासथुः गदयामास गदयामास गदयामासिव गदयामासिम। ततः लुटि परस्मैपदपक्षे गदयिता गदयितारौ गदयितारः गदयितासि गदयितास्थः गदयितास्थ गदयितास्मि गदयितास्वः गदयितास्मः आत्मनेपदपक्षे गदयिता गदयितारौ गदयितारः गदयितासे गदयितासाथे गदयिताध्वे गदयिताहे गदयितास्वहे गदयितास्महे। ततः लृटि परस्मैपदपक्षे गदयिष्यति गदयिष्यतः गदयिष्यन्ति गदयिष्यसि गदयिष्यथः गदयिष्यथ गदयिष्यामि गदयिष्यावः गदयिष्यामः आत्मनेपदपक्षे गदयिष्यते गदयिष्येते गदयिष्यन्ते गदयिष्यसे गदयिष्येथे गदयिष्यध्वे गदयिष्ये गदयिष्यावहे गदयिष्यामहे। ततः लोटि परस्मैपदपक्षे गदयतु गदयतात् गदयतां गदयन्तु गदय गदयतात् गदयतं गदयत गदयानि गदयाव गदयाम आत्मनेपदपक्षे गदयतां गदयेतां गदयन्तां गदयस्व गदयेथां गदयध्वं गदयै गदयावहै गदयामहै। ततः लङि परस्मैपदपक्षे अगदयत् अगदयताम् अगदयन् अगदयः अगदयतम् अगदयत अगदयम् अगदयाव अगदयाम आत्मनेपदपक्षे अगदयत अगदयेताम् अगदयन्ता अगदयथाः अगदयेथाम् अगदयध्वम् अगदये अगदयावहि अगदयामहि। ततः विधिनी परस्मैपदपक्षे गदयेत् गदयेतां गदयेयुः गदयेः गदयेतं गदयेत गदयेयं गदयेव गदयम आत्मनेपदपक्षे गदयेत गदयेयातां गदयेरन् गदयेथाः गदयेयाथां गदयेध्वं गदयेय गदयेवहि गदयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे गद्यात् गद्यास्तां गद्यासुः गद्याः गद्यास्तं गद्यास्ता गद्यासं गद्यास्व गद्यास्म आत्मनेपदपक्षे
गदयिषीष्टगदयिषीयास्तां गदयिषीरन् गदयिषीष्ठाः गदयिषीयास्तां गदयिषीढ्वं गदयिषीय गदयिषीवहि गदयिषीमहि। ततः लुङि परस्मैपदपक्षे अजगदत् अजगदताम् अजगदन् अजगदः अजगदतम् अजगदत अजगदम् अजगदाव अजगदाम। आत्मनेपदपक्षे अजगदता अजगदेताम् अजगदन्त अजगदथाः अजगदेथाम् अजगदध्वम् अजगदे अजगदावहि अजगदामहि। ततः लृङि परस्मैपदपक्षे अगदयिष्यत् अगदयिष्यताम् अगदयिष्यन् अगदयिष्यः अगदयिष्यतम् अगदयिष्यत अगदयिष्यम् अगदयिष्याव अगदयिष्याम। आत्मनेपदपक्षे अगदयिष्यत अगदयिष्येताम् अगदयिष्यन्त अगदयिष्यथाः अगदयिष्येथाम् अगदयिष्यध्वम् अगदयिष्यम् अगदयिष्याव अगदयिष्याम। आत्मनेपदपक्षे अगदयिष्यत अगदयिष्येताम् अगदयिष्यन्त अगदयिष्यथाः अगदयिष्येथाम् अगदयिष्यध्वम् अगदयिष्ये अगदयिष्यावहि अगदयिष्यामहि। अग्रे धातुः उच्यते पतगतौ वा। पदगत्यर्थकः वा वाणिजन्तः वा अदन्तः इत्येके। वा इत्यनेन केचन द्विविधम् अर्थं कथयन्ति। नाम अयम् अणिजन्तः विकल्पेन अस्ति इति केचन कथयन्ति, अयम् अदन्तः विकल्पेन अस्ति इति केचन कथयन्ति। व्याख्याता कथयति गतौ अर्थे पतधातुः णिचं वा लभते इत्यर्थः तदाह वाणिजन्त इति कथयति। आधृषीयत्वाभावात् विकल्पविधिः यद्वा वा शब्दस्य अदन्तत्वे एव अन्वयः णिच् तु नित्य एव तदाह वा अदन्तः इत्येके इति कथयति। प्रथमपक्षे तु अदन्तत्वमेव तदाह आद्ये पतयति मूले उक्तं खलु आद्ये आद्ये पतयति एवम् आद्ये तत्र मूले एकारः अपि स्थापनीयः आद्ये इति आद्ये पतयति इति नाम णिजविकल्पः यत्र भवति पक्षे पतति इति भवति। कथयति अल्लोपस्य स्थानिवत्वान्न वृद्धिः इति भावः। अतः अस्मिन् पक्षे रूपाणि वयं कथयिष्यामः। तत्र आदौ णिच् पक्षे रूपाणि वक्तव्यानि भविष्यन्ति। पतयति पतयतः पतयन्ति पतयसि पतयथः पतयथ पतयामि पतयावः पतयामः। आत्मनेपदपक्षे पतयते पतयेते पतयन्ते पतयसे पतयेथे पतयध्वे पतये पतयावहे पतयामहे। लिटि परस्मैपदपक्षे पतयाञ्चकार पतयाञ्चक्रतुः पतयाञ्चक्रुः पतयाञ्चकर्थ पतयाञ्चक्रतुः पतयाञ्चक्र पतयाञ्चकार पतयाञ्चक्र पतयाञ्चकृप पतयाञ्चकृम। ततः भुवि लिटि पतयां बभूव पतयां बभूवतुः पतयां बभूवुः पतयां बभूविथ पतयां बभूवथुः पतयां बभूव पतयां बभूविव पतयां बभूविम पतयां बभूव पतयां बभूविव पतयां बभूविम। असि लिटि पतयामास पतयामासतुः पतयामासुः पतयामासिथ पतयामासथुः पतयामास पतयामास पतयामासिव पतयामासिम। ततः आत्मनेपदपक्षे पतयाञ्चक्रे पतयाञ्चक्राते पतयाञ्चक्रिरे पतयाञ्चकृषे पतयाञ्चक्राथे पतयाञ्चकृड्वे पतयाञ्चक्रे पतयाञ्चकृवहे पतयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पतयिता पतयितारौ पतयितारः पतयितासि पतयितास्थः पतयितास्थ पतयितास्मि पतयितास्वः पतयितास्मः। आत्मनेपदपक्षे पतयिता पतयितारौ पतयितारः पतयितासे पतयितासाथे पतयिताद्वहे पतयिताहे पतयितास्वहे पतयितास्महे। लृटि परस्मैपदपक्षे पतयिष्यति पतयिष्यतः पतयिष्यन्ति पतयिष्यसि पतयिष्यथः पतयिष्यथ पतयिष्यामि पतयिष्यावः पतयिष्यामः। आत्मनेपदपक्षे पतयिष्यते पतयिष्येते पतयिष्यन्ते पतयिष्यसे पतयिष्येथे पतयिष्यध्वे पतयिष्ये पतयिष्यावहे पतयिष्यामहे। ततः लोटि परस्मैपदपक्षे पतयतु पतयतात् पतयतां पतयन्तु पतय पतयतात् पतयतं पतयत पतयानि पतयाव पतयामः। आत्मनेपदपक्षे पतयतां पतयेतां पतयन्तां पतयस्व पतयेथां पतयध्वं पतयै पतयावहै पतयामहै इति इमानि रूपाणि
लोट्लकारे भवन्ति। लङ आरभ्य रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिपन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्मत्क्रमे एषः 42 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।